अष्टमः सर्गः पुष्पकविमानवर्णनम्। स तस्य मदे भवनस्य संस्थितम् महद्विमानम् मणिरत्नचित्रितम् प्रतप्तजाम्बूनदजालकृत्रिमम् ददर्श वीरः पवनात्मजः कपिः। तदप्रमेया प्रतिकारकृत्रिमम् कृतम् स्वयं साध्विति विश्वकर्मणा दिवं गतं वायुपते प्रतिष्ठितम् राजदादित्यपतस्य लक्ष्मवत् न तत्र किञ्चिन्न कृतं प्रयत्नतो न तत्र किञ्चिन्न महारत्नवत् न ते विशेषा नियतासुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत् तपःसमाधान पराक्रमार्जितं मनःसमाधान विचारचारिणम् अनेकसंस्थानविशेषनिर्मितं ततस्ततस्तुल्यविशेषदर्शनम् मनःसमाधाय सुशीघ्रगामिनं दुरावरं मारुततुल्यगामिनं महात्मनां पुण्यकृतां महद्भिनां यशस्विनामग्र्यम् उदानिवालयम् विशेषमालम्ब्य विशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दुनिर्मलं विचित्रकूटं शिखरं गिरेर्यथा वहन्ति यं कुण्डलशोभितानना महाशना व्योमचरा निशाचराः विवृतविध्वस्तविशाललोचना महाजवाभूतगणा सहस्रशः वसन्तपुष्पोत्करचारुदर्शनम् वसन्तमासादपीकान्तदर्शनम् सपुष्पकं तत्र विमानमुत्तमं ददर्श तद्वानरवीरसत्तमः इति श्रीमद् रामायणे सुन्दरकाण्डे अष्टमः सर्गः।